नमस्काराः सुहृदः सिद्धान्तकौमुद्याः भ्वादिपाठे अद्य सप्तपञ्चाशदधिकशततमः पाठः प्रारभ्यते। तत्र भवतां सर्वेषां स्वागतम् अस्ति। विगते पाठे घटादयो मितः इति गणसूत्रं व्याख्याय जनी ज्रीष् क्नसुरञ्जो मन्ताश्च इति गणसूत्रस्य मतभेदेन पाठभेदम् आधृत्य अर्थद्वयं विवृतम्। तत्र जनि प्रभृतीनां धातूनाम् उदाहरणानि अपि वक्तव्यानि। जनि प्रादुर्भावे दिवादौ पठिष्यते। शन विकरणो धातुः आत्मनेपदी वर्तते। यस्य लटि जायते जायेते जायन्ते इत्यादीनि रूपाणि भवन्ति। सोऽयं धातुः मित्वार्थम् अत्र गणसूत्रे पठितः। मित्वात् णौ मितां ह्रस्वः इति ह्रस्वो भवति। तेन जनधातोः णौ णिचि णिचः मित्वात् णिचः णित्वात् धातोः उपधायाः अकारस्य वृद्धौ आकारे जान इ इत्यत्र जनि ज्रीष् क्नसुरञ्जो मन्ताश्च इति गणसूत्रेण जनधातोः मित्वे मितां ह्रस्वः इत्यनेन उपधायाः आकारस्य ह्रस्वे जनि इति णियन्तो धातुर्जायते। तस्मात् लटिति पिशपि गुणे अयादेशे जनयति इति रूपं भवति। यदि अनेन सूत्रेण मित्वं न विधीयेत तर्हि जानयति इति अनिष्ट रूपापत्तिः स्यात्। अतः इष्ट सिद्ध्यर्थम् अनेन गणसूत्रेण जनधातुर्मित्वं विहितम्। प्रयोगः अस्ति नीतिवाक्ये। संपदि यस्य न हर्षो विपदि विषादो रणे न भीरुत्वं तं भुवनत्रयतिलकं जनयति जननी सुतं विरलम्। अत्र पद्ये जनयति इति प्रयोगः अस्ति। या जनयति सैव जननी भवति। माता पिता जनको भवति। जनयति इति जनकः। यदि मित्वं न स्यात् तर्हि किं रूपं स्यात्? जानकः। जानकः इति प्रयोगो न भवति। पितरि अर्थे जनकः इति प्रयोगो भवति। मातरि अर्थे जननी इति प्रयोगो भवति। एते प्रयोगाः जनधातोः मित्वात् सम्पद्यन्ते। तथैव अग्रे ज्रीष धातुः अयमपि दिवादौ पठिष्यते। ज्रीष झ्रीष वयोहानौ सः षित् वर्तते। षितः अत्र ग्रहणम् अस्ति इति ग्रन्थकृन्मतम्। अन्यमतम् अपि उक्तम्। केषाञ्चित् मते ज्री इति अशित् एव पठितः। अग्रे श्नसु धातुरस्ति, परन्तु ग्रन्थकृता ज्रीस् इति षित् कथितः। षित् धातुः वर्तते दिवादौ। षिद् भिन्नः षकारानुबन्धरहितः ज्री इति धातुः वर्तते क्रियादौ। ग्रन्थकृन्मते क्रियादेर् ग्रहणं नास्ति अत्र, अपि तु दिवादेर् ग्रहणम् अस्ति। ज्री धातोर्निचि णिचः णित्वात् धातोः रडीकारस्य अचो इणिति इति वृद्धौ रपरत्वे जार ई इत्यत्र जनी ज्रीष् क्नसुरञ्जो मन्ताश्च इति गणसूत्रेण धातोर्मित्वात् मितां ह्रस्वः इति उपधायाः आकारस्य
ह्रस्वे कृते जरी इति ण्यन्तो धातुर्भवति तस्य लडादौ जरयति इत्यादयः प्रयोगाः भवन्ति। पयः पयो जरयति इति प्रसिद्धं वाक्यमस्ति। प्रथमं पयः इति पदं दुग्धवाचकं कर्तृपदं, पयः अर्थात् दुग्धं। द्वितीयं पयः इति पदं जलवाचकं कर्मपरं, पयः अर्थात् जलं जरयति, अग्नितापेन नाशं प्राप्तुं गमयति, नाशयति। दुग्धजलयोः मिश्रणे अग्नौ तापे दाहेन प्रथमं जलम एव दहति, दुग्धं प्रथमं न जलति। यावत् पर्यन्तं जलांशो भवति तावत् पर्यन्तं जलं जीर्यति, दह्यते। पश्चात् सर्वस्मिन् जलभागे दग्धे सति पश्चात् दुग्ध भागोपि दह्यते। अतः प्रसिद्धः प्रयोगः पयः पयो जरयति, दुग्धं जलं जरयति। ग्रंथकृन् मते क्रियादिगण पठितस्य ज्रि धातोस्तु मित्वाभावात् जारयति इत्येव प्रयोगो भवति। तस्य मित्संज्ञा नास्ति, अतः ह्रस्वादेशो न भवति। परन्तु अन्य मते अत्र शितः ग्रहणं नास्ति, अपितु शकारानुबन्धरहितस्य निरनुबन्धकस्यैव ग्रहणम् अस्ति ज्रि इति। तन्मते तु क्रियादिगण पठितस्यापि ज्रि धातोः मित्वात् तस्यापि जरयति इति प्रयोगो भवति। मतद्वयं व्याख्यातम्। अग्रे क्नश धातुः अस्ति तर्हि तस्य क्नसयति इति प्रयोगः। मतान्तरे यदि श्नसु धातुः अस्ति तर्हि तस्य स्नसयति इति प्रयोगः। अग्रे अमन्ताः धातवः ये सन्ति तेपि मितो भवन्ति। यथा गम धातुः अमन्तः अस्ति, रम धातुः, क्रम धातुः, एते धातवो मितो भवन्ति। मित्वात् मितां ह्रस्वः इति णौ उपधायाः ह्रस्वो भवति। अतएव गम धातोर् णिचि गम ई णित्वात् उपधा वृद्धौ गाम ई अत्र जनि ज्रीष् क्नसुरञ्जो मन्ताश्च इति गणसूत्रेण अमन्तत्वात् गम धातोर् मित्वे मितां ह्रस्वः इति उपधा ह्रस्वे गमी इति ण्यन्तो धातुर्भवति। तस्मात् गमयति इति प्रयोगः। यज्ञदत्तः गच्छति तं देवदत्तः प्रेरयति इति देवदत्तः यज्ञदत्तं गमयति। एवं प्रकारेण प्रयोगो भवति। द्विकर्मकोऽयं धातुर्जायते। गति बुद्धि प्रत्यवसानार्थ शब्द कर्मा कर्मकाणा मणि कर्ता सणौ इत्यनेन अण्यन्तस्य कर्तुः ण्यन्तावस्थायां कर्म संज्ञा भवति। शत्रु न गमयत् स्वर्गम् उदाहरणम्। शत्रवः स्वर्गं अगच्छन् तान् श्रीहरिः प्रैरयत् इति श्रीहरिः शत्रून् स्वर्गम् अगमयत्। तथैव रम धातुः अमन्तः अस्ति, तस्यापि णौ वृद्धौ पुनः मितां ह्रस्वः इति मित्वेन ह्रस्वे रमयति इति प्रयोगो भवति। तथैव क्रम धातोः क्रमयति इति प्रयोगो भवति। एवं अन्यानि अपि अमन्त धातु रूपाणि ऊहनीयानि। ज्ञातम् अस्य गणसूत्रस्य व्याख्या पूर्णा जाता। एते धातवः घटादौ पठिताः न सन्ति, अतः एतेषां मित्वार्थम् इदं पृथक् गणसूत्रं कृतम्। घटादि पठितानां तु
घटादयो मितः इत्यनेन भवति मित संज्ञा, किंतु जनी ज्रीश कनसु रंज, रंज धातु मध्ये न उदाहरितः, रंज धातु अपि अस्ति, रंज धातु अपि मिद भवति, अयमपि घटादि पठितो नास्ति, अतः गणसूत्रेऽस्मिन् तस्य ग्रहणम् अस्ति। अस्य उदाहरणं वक्तव्यम्। रंज धातोर णिचि णौ रंज इत्यस्य उपधायाः नकारस्य लोपो भवति आखेटे अर्थे। रंजे रणौ मृगरमणे न लोपो वक्तव्यः इति वार्तिकम् अस्ति। अनेन वार्तिकेन किं भवति? आखेटे अर्थे रंज धातोर नकारस्य लोपो भवति। राजानः आखेट क्रीडां कुर्वन्ति, वनं गत्वा पशून् आखेटे निघ्नन्ति, तत्र रंज धातोः यदि प्रयोगः अस्ति तर्हि नकारस्य लोपो भवति। रंज धातुः अयं भ्वादौ अपि अस्ति, दिवादौ अपि अस्ति। अग्रे आयास्यति रंजरागे। रंज धातुः शब् विकरणः अपि अस्ति भ्वादिगणे, दिवादिगणे शन विकरणः अपि अस्ति, किंच उभयपदी अस्ति। भ्वादिगणे रजति रजते वा, दिवादिगणे रज्यति रज्यते वा, एतादृशाः प्रयोगाः भवन्ति। मृगाः रजन्ति अथवा रज्यन्ति, तान् राजा रजयति। प्रेरणायां हेतुमति च इति णिचि प्रत्यये रंज इ इत्यत्र आखेटे अर्थे सति रंजे रणौ मृगरमणे न लोपो वक्तव्यः इति वार्तिकेन। वार्तिके मृगरमणम् इत्यस्य अर्थः अस्ति आखेटकम्। आखेटे अर्थे किं भवति? रंज धातोः उपधायाः नकारस्य लोपो भवति। नकार लोपे कृते रज इ इति अवशिष्टम्। णौ णित्वात् उपधायाः अकारस्य वृद्धिर्भवति, अतः उपधायाः राज इ। पुनः जनी ज्रीश क्नसु रंजो मन्ताश्च इति गणसूत्रेण रंज धातुर्मित्वात् मितां ह्रस्वः इति उपधायाः आकारस्य ह्रस्वो भवति। ह्रस्वे कृते किं रूपं जायते? रजयति मृगान् राजा। यदा मृगरमणं नास्ति तदा न लोपो न भवति, तदा तु रंजयति इति प्रयोगः भवति। तत्र तु उपधायाम् अकारस्य अभावात् न वृद्धिः नापि ह्रस्व प्रसंगः। वृद्धिरपि अचः एव भवति, ह्रस्वः अपि अचः एव भवति। रंज धातौ उपधायां नकारस्य सत्वात् तत्र वृद्धेर् वा ह्रस्वस्य वा प्रसंगो नास्ति। रंजयति पक्षिणः अथवा रंजयति मृगान्। अत्र रंजयति इत्यस्य अर्थः आखेटो नास्ति, अपितु मृगान् तृणादि अन्नादि दानेन तोषयति इत्यर्थो भवति। भवतु तर्हि अग्रे चरणीयं पंक्तिस्तु व्याख्याता पूर्वमेव जनी ज्री श्नशु इति पठित्वा श्नशु निरसने इति दैवादिकम् उदाहरन्ति केचन। तेषां मतम् अपि उदाहरितम्। अग्रे गणसूत्रम् अस्ति ज्वल हुवल मल नमाम् अनुपसर्गाद् वा। पूर्वमपि अस्य गणसूत्रस्य सामान्यतया उल्लेखः अस्माभिः कृतः एव। ज्वल हुवल हुमल एतेषां धातूनां प्रयोग विषये अनेन गणसूत्रेण किं क्रियते? ज्वल हुवल हुमल नम एतेषां धातूनां निरुपसर्गाणाम् उपसर्गरहितानां मित्वं विकल्पेन भवति। यदि ज्वलादयः धातवः निरुपसर्गाः भवन्ति तर्हि तेषां मित्वं घटादयो मितः इति सूत्रेण
ज्वल हुवल हुमल हुमला ज्वल हुवल हुमल एतेषां त्रयाणां तथा नम धातोः मित्वं जनि ज्रीष् क्नसु रञ्जो मन्ताश्च इति गणसूत्रेण प्राप्तम् अस्ति। ज्वलादयः त्रयः धातवः घटादिपठिताः सन्ति, अतः त्रयाणां मित्वं घटादयो मितः इति गणसूत्रेण प्राप्तं। किंच नम धातुः अमन्तः अस्ति, अतः अस्य मित्वं जनि ज्रीष् क्रसु रञ्जो मन्ताश्च इति गणसूत्रेण प्राप्तम्। एतेषां सर्वेषां चतुर्णाम् अपि धातूनां मित्वं नित्यं प्राप्तम् अस्ति। तं बाधित्वा अनेन गणसूत्रेण विकल्पेन मित्वं विधीयते। कदा? यदा एते धातवः उपसर्गरहिताः भवन्ति। यदि सोपसर्गाः स्युः तदा तु नित्यमेव मित्वं भविष्यति। येषां मित्वं वा प्राप्त विभाषेयम्, मित्वे नित्यं प्राप्ते सति तं नित्य प्राप्तं तत् मित्वं बाधित्वा अनेन गणसूत्रेण विकल्पेन विधानं भवति। अतः इयं प्राप्त विभाषा। प्राप्ते सति विभाषा प्राप्त विभाषा, अप्राप्ते सति विभाषा अप्राप्त विभाषा, अप्राप्ते च या विभाषा सा प्राप्ता प्राप्त विभाषा भवति। उदाहरणम् अस्ति ज्वलयति ज्वालयति। ज्वल धातुः घटादिः अस्ति, घटादित्वात् णौ प्रत्यये घटादयो मितः इत्यनेन मित्वं नित्यं प्राप्तं। तद् बाधित्वा उपसर्गरहितत्वात् ज्वल हुवल हुमल नमाम् अनुपसर्गाद् वा इति गणसूत्रेण विकल्पेन मित्वं भवति। मित्वपक्षे णौ उपधायाः अकारस्य वृद्धौ सत्यां पुनः तस्य आकारस्य मितां ह्रस्वः इति ह्रस्वादेशो भवति। अतः ज्वलयति इत्यपि प्रयोगो भवति। तथा च मित्व विकल्प विधानात् मित्वाभाव पक्षे वृद्धौ सत्यां ज्वालयति इत्येव रूपं भवति। तत्र आकारस्य ह्रस्वो न भवति। अतः मित्व पक्षे ज्वलयति, मित्वाभाव पक्षे ज्वालयति। तथैव हुवल धातोः वलयति वालयति, हम्मल धातोः मलयति मालयति, नम धातोः नमयति नामयति इत्येवं प्रयोग द्वैविध्यं भवति। उपसृष्टे तु नित्यं मित्वं। यदि एते धातवः सोपसर्गाः भवन्ति, उपसर्गपूर्वकाः भवन्ति, तर्हि विकल्पेन मित्वं न भवति, अपितु येन येन सूत्रेण प्राप्तं तेन तेन नित्यमेव भवति। यथा प्रज्वलयति, प्र इति उपसर्गपूर्वकः ज्वल धातुः अस्ति, अतः इदं गणसूत्रं न प्रवर्तते। ज्वल हुवल हुमल नमाम् अनुपसर्गाद् वा इति उपसर्गरहितत्वाभावात् निरुपसर्गकत्वाभावात् सोपसर्गकत्वे सति इदं सूत्रं गणसूत्रं न प्रवर्तते। तर्हि किं भवति? ज्वल धातोः घटादित्वात् घटादयो मितः इति गणसूत्रेण नित्यमेव मित्वं भवति। मित्वे नित्यमेव ह्रस्वः, अतएव प्रज्वलयति इति एक एव प्रयोगो भवति। तथैव हुवल धातोः प्रहुवलयति एकमेव रूपं, हुमल धातोः प्रहुमलयति एकमेव रूपं, नम धातोः उन्नमयति इति एकमेव रूपं भवति। उन्नमयति प्रणमयति संनमयति। उपसृष्टे तु नित्यं मित्वं प्रज्वलयति। कथं तर्हि प्रज्वालयति उन्नामयति इति आशंका वर्तते, प्रश्नः अस्ति। प्रज्वलयति इति एकमेव रूपं भवति इति भवद्भिः उक्तं, सोपसर्गस्य नित्यं मित्व विधानात्। तर्हि अस्माभिः श्रूयते दृश्यते पठ्यते यत् क्वचित् प्रज्वालयति एवम् अपि प्रयोगो भवति, श्रूयते। एवमेव उद उपसर्गपूर्वकस्य नम धातोः उन्नामयति इति। तर्हि एतादृशाः प्रयोगाः कथं स्युः? अत्र सोपसर्गकस्य धातोः नित्यमेव
मित्तुसत्वात्। केन प्रयोगेन भवितव्यं? प्रज्वलयति, उन्नमयति। इत्यनेन प्रयोगेन भवितव्यं, न तु प्रज्वालयति उन्नामयति इति। अस्याः आशंकायाः समाधानं कृतं वर्तते घयन्तात् तत् करोति इति णौ। समाधानमिदमस्ति। अत्र प्रपूर्वकात् ज्वलधातोः साक्षात् प्रेरणायाम् अनिच् नास्ति, अपितु प्रक्रियायाम् अन्यः क्रमः वर्तते। सः क्रमः कः? प्रज्वलनम् इत्यस्मिन् अर्थे भावे घञ् प्रत्यये घयः ङित्वात् ज्वलः उपधायाः अकारस्य वृद्धौ प्रज्वालः इति प्रयोगः। प्रज्वलनं प्रज्वालः एवं उन्नमनम् उन्नामः। तस्मात् घयन्तात् प्रज्वालं करोति उन्नामं करोति इत्यस्मिन् अर्थे तत् करोति तदा चष्टे इति सूत्रेण गणसूत्रेण किं भवति? अणिच् प्रत्ययो भवति। धात्वर्थे अणिच् विधीयते। तस्मिन् अणिचि परतः प्रज्वाल शब्दस्य उन्नाम शब्दस्य अन्त्यस्य अकारस्य इष्ठवत्वात् लोपो भवति। लोपेन अकारस्य लोपो भवति। अकार लोपे कृते सम्मेलने प्रज्वाली उन्नामी इति नियंतो धातुर्जायते। तस्मात् धातोः रूपम् अस्ति प्रज्वालयति उन्नामयति इति। तत्र पुनः आशंकितुं शक्यते यत् अकारस्य लोपे कृते प्रज्वाल इ उन्नाम इ अत्र भवतु मितां ह्रस्वः इति ह्रस्वादेशः। तस्य समाधानम् इदं स्यात् यत् अल्लोपस्य स्थानिवद् भावेन अचः परस्मिन् पूर्वविधौ इत्यनेन स्थानिवद् भावेन अकारः उपधाभूतो न भवति। अकारस्य स्थानिवद् भावे अन्त्यः अकारः। तस्मात् पूर्वः प्रज्वाल इत्यत्र लकारः, उन्नाम इत्यत्र मकारः। उपधायां लकारः मकारो वा अस्ति, उपधायां अकारः आकारो वा नास्ति। अतः मितां ह्रस्वः इत्यस्य प्रसंग एव न भवति। अल्लोपस्य स्थानिवद् भावेन आकारस्य उपधात्वा भावात् ह्रस्वा भाव प्रसंगः। ह्रस्वस्य प्रसंगो नास्ति। एवं च कृदन्तात् घयन्तात् प्रज्वाल शब्दात् उन्नाम शब्दात् तत् करोति तदा चष्टे इति गणसूत्रेण निचि प्रत्यये धात्वर्थे एतानि रूपाणि भवन्ति। न तु साक्षात् धातोः णिचि प्रत्यये। प्रेरणार्थके णिचि प्रत्यये एते प्रयोगाः न सन्ति। तदा तु प्रज्वलयति उन्नमयति इत्येव एकमेव रूपं भविष्यति। कथं संक्रामयति इति? मितां ह्रस्वः इति सूत्रे वाचित् विरागे इत्यतो वा इत्यनुवर्त्य व्यवस्थित विभाषाश्रयणात् इति वृत्तिकृत एतेन रजो विश्रामयन् राज्ञां दुर्यान् विश्रामयेति सः इत्यादि व्याख्यातम्। अस्याः पंक्तेः व्याख्याने कश्चन कालः अपेक्ष्यते। मन्ये समयाभावात् इदानीं व्याख्यानं भवितुं नार्हति। अग्रिमे पाठे अस्याः पंक्तेः व्याख्यानं विधास्यते। ओम शांति शांति शांति।